येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अष्टाध्यायी पारायणं कुर्मः। रूपसुधा भगिनी। नमस्ते भगिनी। नमस्ते। एक निमिष। सप्ताध्याय 49 स्नान 7141 लोपस्यात्मने पदेषु पदमिव घमोध्वात् यजद्वैनमिति च तस्य तात तप्तनत्तनथनाश्च इदन्तोमसि तोयक इष्ट्वीनमिति च इष्टीनमिति च स्त्राख्यादयश्च आञ्जसेरसुक् लभे अश्व सप्तनो ಅದಕ್ಕರ್ಥ ಸೂತ್ರ अश्वक्षार आमिष 51 अश्वक्षार वृष अश्वक्षीर वृष लवनानात्म आत्मप्रीतौ ख्यचि अश्वक्षीर वृष लवनानात्म आत्म प्रीतौ ख्यचि आमि सर्वनाम्न सुट त्रेस्त्रयः क्रस्वनद्यापो नुट षट्वतुभ्यश्च षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि घोःपादान्ते इदितो नुं धातोः क्षेमुचादीनां मस्जिनशोर्जलि अस्तु भगिनी, धन्यवादः। नेक्स्ट लभेश्च I will ask somebody else to tell. रधि अगला சொல்லுவா மேடம் रधि झबो रझि नेट्य लिटि रधेः रभेर शब्लिठोः लभेश्च आंगो इ उपात् प्रशंसायाम् उपसर्गात् खल्घयोः नदृसृभ्यो केवलाभ्यां न सुदुर्भ्यां केवलाभ्यां नसुदुर्भ्यां केवलाभ्यां विभाषा छिन्नमूलोः उगिदचां सर्वनामस्थान धातोः उगिदचां सर्वनामस्थाने धातोः उगिदचां मैडम उगिदचां सर्वनामस्थाने धातोः उगिदचां सर्वनामस्थाने धातोः। नेक्स्ट मैडम वीडियो युजेर समासे नपुंसकस्य झलच्छः इकोचि विभक्तौ तृतीयादिषु भाषित पुंसकं पुंवद्गलवस्य
भाषित पुंस्कं पुंवद्गालवस्य पुंवद्गालवस्य तृतीयादिषु पुंस्कं पुंवद्गालवस्य पुंवद्गालवस्य अस्थिदधि सत्यक्ष्णामन अनङ्उदात्तः अनङ्उदात्तः अस्थिदधि सत्यक्ष्ण मन उदात्तः अक्ष्णामनङ्उदात्तः अस्थिदधि सत्यक्ष्णामन उदात्तः छन्दस्यपि दृश्यते ईच द्विवचने नाभ्यस्ताच्चतुः वा नपुंसकस्य आच्छीनद्योर्नुम् शप्ष्यनोर्नित्यम्। अस्तु, धन्यवादः। धन्यवादः भगिनी। साई नव्या। लघुकौमुदी पठति वा? आम्। धेनुर्मतिवत् स्त्रियाञ्च त्रिवाचे क्रोष्टशब्दस्तृजन्तवद्रूपं लभते ऋण्येभ्यो ङीप् ऋदन्तेभ्यो नान्तेभ्यश्च स्त्रियां ङीप् क्रोष्ट्री गौरीवत् भ्रूः श्रीवत् स्वयंभूः पुंवत् न षट्स्वस्त्रादिभ्यः ङीप्टापौ नस्तः स्वसा तिस्रश्चतस्रश्च ननान्दा दुहिता तथा यातामातेति सप्तैते स्वस्त्रादय उदाहृताः स्वसा स्वसारौ माता पितृवत् शशिमातृः द्यौर्गौवत् राः पुंवत् नौर्ग्लौर्वत्। अस्तु, अभ्यासं वदति वा? आम्। सूत्रम् अनुवृत्तिः सूत्रार्थः। आम्। तस्य प्रथमः अस्ति। सूत्रद्वयं वदतु, 12 13 सूत्रद्वयं वदतु, अनन्तरं ताङ्गसिङ्गसामीनात्स्याः तस्य अनुवृत्तिः अङ्गस्य इति तत्र अधिकारः अस्ति, विभक्ति विपरिणामेन अङ्गात् इति भवति। अतोऽभिसैस् इत्यतः अतः इति अनुवर्तते। सूत्रार्थः अदन्तात् टादीनाम् इनादयः स्युः। अस्तु, समीचीनं। ताङ्गसिङ्गसामीनात्स्याः अतः इति अनुवर्तते, अङ्गाधिकारः अस्ति। अतः अदन्तात् अङ्गात् परस्य टाङ्गसिङ्गसाम् एतेषां त्रयाणाम् इन आत्स्या स्या इति स्य इति क्रमेण आदेशाः भवन्ति। अस्तु, अग्रिमं 13 ज्ञेयः अनुवृत्तिः अङ्गस्य इति अधिकारः अस्ति, अतोऽभिसैस् इत्यतः अतः इति अनुवर्तते। सूत्रार्थः अतोऽङ्गात् परस्य ज्ञेर्यादेशः इति। समीचीनम्। ज्ञेयः अतोऽभिसैस् इत्यतः अतः इति अनुवर्तते। सो अतः अङ्गात् परस्य ज्ञेः यकारात् यादेशः भवति इति। 14 वदतु। सर्वनाम्नस्मै अत्रापि अङ्गस्य इति अधिकारः अस्ति, अतोऽभिसैस् इत्यतः अतः इति अनुवर्तते। ज्ञेर्यः इत्यतः ज्ञेः इति अनुवर्तते। सूत्रार्थः अतः सर्वनाम्नः ज्ञे इत्यस्य स्मै स्यात्। धन्यवादः। सर्वनाम्नस्मै इति तत्र सर्वमपि अत्र 7.1 सप्तमाध्याये प्रथमपादः अस्ति। अत्र सम्पूर्णमपि अङ्गाधिकारः एव। सो अङ्गस्य अङ्गात् यथा स्थलं तत्र अङ्गाधिकारः वर्तते। अत्र विशिष्य सर्वनाम्नः स्मै
ञेर्यः इत्यतः ञेः, अतः अतोऽभिसैस् इत्यतः अतः इति अनुवर्तते। अतः अदन्तसर्वनाम्नः परस्य ञेः, ञेः चतुर्थी एकवचनं, ञेः स्मै आदेशः भवति। अदन्तसर्वनाम्नः परस्य ञेः स्मै आदेशः भवति इत्यर्थः। प्रवीणा भगिनी, अग्रिमं प्रवीणा भगिनी। आम् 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 महोदय, अहं तत्र गच्छामि। मम 15 सूत्रं मम फैल् उद्घाटयितुं न शक्नोमि इति दृश्यते। अनन्तरं वदामि वा? अस्तु, चिन्ता नास्ति। धन्यवादः भगिनी। श्यामला भगिनी। नमस्ते। श्रूयते? श्रूयते भगिनी, श्रूयते। वसिन्योः स्मात् स्मिनौ अनुवृत्तिः अतः सर्वनाम्नः। सूत्रम् अतः सर्वनाम्नः एतयोः एतौ स्तः सर्वनामशब्दस्य अदन्तात् अङ्गात् परस्य ङसि प्रत्ययस्य स्मात् आदेशः तथा ङि प्रत्ययस्य स्मिन् आदेशः भवति। समीचीनं। सो ङसिन्योः स्मात् स्मिनौ अतः सर्वनाम्नः इति उभयमपि अनुवृत्तिः। अदन्तात् सर्वनाम्नः परस्य ङसि प्रत्ययस्य स्मात् आदेशः ङि प्रत्ययस्य स्मिन् आदेशः भवति। अग्रिमं वदामि वा? वदतु। पूर्वादिभ्यो नवभ्यो वा अनुवृत्तिः ङसि ञोः स्मात् स्मिनौ अनुवृत्तिः अतः सर्वनाम्नः। एभ्यो ङसिन्योः स्मात् स्मिनौ वा स्तः पूर्वादिभ्यः नवभ्यः सर्वनाम शब्देभ्यः परस्य ङसि ङि प्रत्ययोः क्रमेण स्मात् स्मिन् आदेशौ विकल्पेन भवतः। समीचीनं। पूर्वादिभ्यो नवभ्यो वा, पूर्वतनसूत्रात् ङसिन्योः स्मात् स्मिनौ अतः सर्वनाम्नः सर्वमपि अनुवर्तते। पूर्वादिभ्यः नवभ्यः, सो नव, तत्र नव शब्दाः वर्तन्ते, तेभ्यः परस्य ङसिन्योः स्मात् स्मिनौ विकल्पेन भवतः इति अर्थः। जसषि अनुवृत्तिः अतः सर्वनाम्नः अदन्तात् सर्वनाम्नो जसः षि स्यात्। सर्वनाम शब्द सूत्रार्थः सर्वनाम शब्दस्य अदन्तात् अङ्गात् परस्य जस् प्रत्ययस्य षि आदेशः भवति। जसषि तत्रापि अतः सर्वनाम्नः इति अनुवर्तते। अदन्तात् सर्वनाम्नः परस्य जस् प्रत्ययस्य षि आदेशः। औङ आपः अनुवृत्तिः षि आबन्तात् अङ्गात् परस्य औङः षि स्यात्। आबन्तात् अङ्गात् परस्य औ औट् प्रत्ययोः षि आदेशः भवति। समीचीनं, धन्यवादः। धन्यवादः। सो औङ आपः, तत्र षि जसषि इत्यतः षि इति अनुवर्तते। आबन्तात् अङ्गात् परस्य औङः, औङः इत्यनेन औ औट्, सो प्रथमा द्वितीया विभक्त्योः द्विवचन प्रत्ययः, औङः षि आदेशः भवति इति अर्थः। अग्रिमखण्डः अस्ति 92 तः 97 पर्यन्तम्। पार्वती भगिनी। हरि ओं भगिनि। हरि ओं। सप्तमाध्याये प्रथमपादे 92तमं सूत्रं सख्युरसम्बुद्धौ। अनुवृत्तिः नित् सर्वनाम स्थाने। सूत्रार्थः सखी शब्दात् विहितः असम्बुद्धिवाचकः सर्वनामस्थान प्रत्ययः नित्वद् भवति।
समीचीनं सो सख्युरसम्बुद्धौ नित् इति अनुवर्तते सर्वनामस्थाने इति सो सख्युः अङ्गात् परं सम्बुद्धि असम्बुद्धौ इति अस्ति ततः असम्बुद्धिवर्जं सर्वनामस्थान प्रत्ययः निद्वद् भवति इति अर्थः। सप्तमाध्याये प्रथमपादे 93तमं सूत्रम् अस्ति अनङ्सौ अनुवृत्तिः सख्युः असम्बुद्धौ सर्वनामस्थाने सूत्रार्थः अस्ति सखी शब्दस्य असम्बुद्धिवाचके सुप्रत्यये परे अनङ् आदेशः भवति। समीचीनं अनङ्सौ अत्र सर्वनामस्थाने अपि अस्ति अत्र विशिष्य सौ इति उक्तत्वात् सर्वनामस्थाने इति नापेक्षते विशिष्य सुप्रत्ययः इति अस्ति सो सख्युः अङ्गस्य असम्बुद्धौ सुप्रत्यये परे अनङ् आदेशः भवति। वस्तु सर्वनाम अनुवृत्ति इति अष्टाध्याय्यां प्रदर्श्यते परन्तु अत्र विशिष्य सौ इति अस्ति। अस्तु धन्यवादः भगिनि। अग्रिमं सूत्रं वदामि वा? वक्तुमिच्छति वा? अस्तु सप्तमाध्याये प्रथमपादे 94तमः सूत्रम् अस्ति विभूषणस्फुरुदंसो निहंसा च अनुवृत्तिः ऋदुषणस्फुरुदंसो नेहसां च अनुवृत्तिः अनङ् सौ असम्बुद्धौ सर्वनामस्थाने सूत्रार्थः भवति ऋदन्तशब्दानां तथा उशनस् पुरुदंसस् अनेहस् एतेषां शब्दानाम् असम्बुद्धौ सुप्रत्यये परे अनङ् आदेशः भवति। समीचीनम् ओके सो ऋदुषणस्फुरुदंसो अनेहसां च अनङ् इति अनुवर्तते सौ असम्बुद्धौ सो ऋदन्तानां पुनः उशनस् आदिशब्दानाम् असम्बुद्धौ सुप्रत्यये परे अनङ् आदेशः भवति। सप्तमाध्याये प्रथमपादे 95 सूत्रम् अस्ति त्रिज्वत् क्रोश Sorry, I think by mistake I muted. Parvati Bhagini, you were saying no? आं भगिनि पुनः वदामि वा? त्रिज्वत् क्रोष्टुः अनुवृत्तिः असम्बुद्धौ सर्वनामस्थाने सूत्रार्थः भवति असम्बुद्धिवाचके सर्वनामस्थाने क्रोष्टुशब्दः त्रिज्वत् भवति। अस्तु समीचीनं धन्यवादः। धन्यवादः। सो त्रिज्वत् क्रोष्टुः असम्बुद्धौ पुनः सर्वनामस्थाने वर्तते असम्बुद्धौ सर्वनामस्थाने परे क्रोष्टुशब्दः त्रिज्वत् भवति सो त्रिजन्तवत् रूपाणि भवन्ति। अग्रिमम् भवानी भगिनी भवानी भगिनी चित्रा भगिनी नमस्ते भगिनी। चित्रा भगिनी आं भगिनी वदामि। अग्रिमं सूत्रमस्ति स्त्रियां च त्रिज्वत् क्रोष्टुः इत्यस्मात् त्रिज्वत् क्रोष्टुः अनुवर्तते
अङ्गाधिकारी अस्ति सूत्रार्थः स्त्रीवाची क्रोष्टुशब्दः त्रिजन्तवद् रूपं लभते स्त्रीलिङ्गे क्रोष्टुशब्दः त्रिज्वत् भवति इत्यर्थः अग्रिमम् अस्ति विभाषा तृतीया दिश्वचि तत्र क्रोष्टुः त्रिज्वत् अनुवृत्तिः पूर्वतनसूत्रात् सूत्रार्थः अजादिषु तृतीयादिषु क्रोष्टुर्वा त्रिज्वत् अर्थात् तृतीयादिषु अजादिषु विभक्तिषु क्रोष्टुशब्दस्य विकल्पेन त्रिज्वत् भावः भवति इत्यर्थः समीचीनं धन्यवादः धन्यवादः स्त्रियां च इत्यनेन तत्र त्रिज्वत् क्रोष्टुः इत्यतः उभयमपि अनुवर्तते स्त्रीलिङ्गे स्त्रीलिङ्गवाची क्रोष्टुशब्दः त्रिज्वत् भवति सो सर्वत्रापि नाम तत्र मूलरूपमेव क्रोष्टु इति भवति पुनः अग्रिमं विभाषा तृतीयादिष्वचि अत्रापि त्रिज्वत् क्रोष्टुः इति अनुवर्तते अजादिषु तृतीयादिषु अजादि विभक्ति प्रत्ययेषु क्रोष्टुशब्दः विकल्पेन त्रिज्वत् भवति सो तृतीया विभक्ति आरभ्य यत्र यत्र अजादि प्रत्ययाः सन्ति तत्र क्रोष्टुशब्दः विकल्पेन त्रिज्वत् भवति अत्र गीताश्लोकाः सन्ति लिङ्गविभक्तिवचनानि उद्दिश्य रूप प्रक्रिया लक्ष्मी भगिनी यस्सी लक्ष्मी चंद्रलक्ष्मी मैडम नमस्ते भगिनी नमस्ते अव्यक्तात् व्यक्तयः सर्वाः प्रबन्ध्याः रागमेः रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंज्ञकेः अव्यक्तात् व्यक्तयः सर्वाः एकनिमेषं जस्ट सो एकैकोपि रूप शब्दद्वयं स्वीकर्तुं शक्यते then tell the prakriya so that everybody will get a chance and if it maybe next round comes you can tell. Okay madam. अव्यक्तात् व्यक्ते मैडम शब्दद्वयस्य प्रक्रियां वदतु अव्यक्तात् अकारान्त पंचमी एकवचनं न्यसि प्रत्ययः पुल्लिङ्गः अव्यक्तशब्दकः अव्यक्तन्यसि स्वाजसमुच्चष्टाभ्यां दिस् इत्यनेन न्यसि प्रत्ययः उपदान सारी நிறைய எழுதிட்டேன் ஆனா வரமாட்டேன் படிக்கிறச்ச मैडम टाङ्गसिंहनाम इनात्स्याः इति नसि प्रत्ययस्य आत् आगमः अव्यक्तः आदेशः आत् इति आदेशः अव्यक्त आत् इति अकसवर्णे दीर्घः इति सवर्णदीर्घः भवति अव्यक्तात् जलां जशान्ते इत्यनेन जस्त्वं वा अवसाने इति वैकल्पिकं चर्त्वमपि भवति अत्र तु अव्यक्ताद् इति जष्त्वम् अस्ति सो जष्त्वं वदामः चेत् अलं सो अव्यक्त इति शब्दः पुल्लिङ्ग अकारान्तपुल्लिङ्गः पञ्चमी एकवचनम् अव्यक्त ङसि प्रत्ययः सो अस् ताङ्गसिंहसाम् इनात्स्याः इत्यनेन आत् आदेशः अव्यक्त आत् दीर्घः दीर्घे कृते अव्यक्तात् जलां तशोन्ते इत्यनेन जष्त्वं सो अव्यक्ताद् अस्तु व्यक्तयः द्वितीयपदम् अस्ति व्यक्तयः इकारान्त व्यक्ति शब्दः स्त्रीलिङ्गः प्रथमाविभक्ति बहुवचनं व्यक्ति जस् अस् सौजसमौजस् इत्यनेन जस् प्रत्ययः चुटु इत्यनेन तस्य लोपः जकारस्य अतः व्यक्ते अस् जसि च इति गुणः अतः व्यक्तय
एचो अयवायवः इति अयादेशः सकारस्य ऋत्वविसर्गौ व्यक्तयः। समीचीनम्। इकारान्त सो व्यक्ति शब्दः स्वीकारान्त स्त्रीलिङ्गः प्रथमा बहुवचनं व्यक्ति शब्दः व्यक्ति जसि च सो ह्रस्वान्तम् अङ्गमस्ति ततः जसि च इत्यनेन गुणः भवति व्यक्ते अस् अयादेशः ऋत्वविसर्गौ व्यक्तयः। धन्यवादः भगिनी। थैंक यू मैडम। सुंदरी भगिनी, सुंदरी माता। सुंदरी माता न श्रूयते। श्रूयते इदानीं श्रूयते किम्? श्रूयते। सर्वा शब्द आकारान्त सर्वनाम शब्द सामान्य शब्दः प्रथमा विभक्ति बहुवचने जस् प्रत्ययः जस् जचुतु इति गच्छति अकः अस् इति शिष्यते अकः सवर्णे दीर्घः इति सर्वास् ऋत्वविसर्गौ इति सर्वाः। अग्रिमपि वक्तुं शक्यते एकनिमिषं। सो सर्वा इति आकारान्त स्त्रीलिङ्ग सर्वनामशब्दः सर्वा शब्दः जस् प्रथमा बहुवचनं जस् प्रत्ययः अकसवर्णे दीर्घः इति दीर्घः भवति। अत्र पूर्वसवर्णदीर्घः प्रथमयोः पूर्वसवर्णदीर्घः इति न भवति यतोहि दीर्घमस्ति। सो दीर्घात् अत्र पूर्वसवर्णः न भवति अकसवर्णे इत्यनेन एव दीर्घः भवति। विसर्गं कृत्वा सर्वाः। अहदागम शब्द पुल्ले प्रथमा सप्तमी विभक्ति एकवचनम् अहदागम शब्द अहदागम नी लशक्वतद्धिते इति केवलम् इ अवशिष्यते। आद्गुण इति अहदागम योग इति आद्गुण इति युगत् अहदागमे रात्यागमे अपि एवमेव। एवमेव सत्यं। धन्यवादः माता। अहरागम शब्दः सप्तमी एकवचनं सो नी प्रत्ययः अहरागम नी इति भवति आद्गुणः अहरागमे। सो तावदेव। एवमेव रात्र्यागमे इत्यपि समानं भवति। हेमा भगिनी। श्रूयते वा भगिनी? नमस्कारः। अग्रिमम् अस्ति अग्रिमश्लोकः खलु भगिनी? तत्र अव्यक्त तदपि करणीयं वा? अस्तु। अव्यक्तसंज्ञक समानमेव। यथा अहरागमे आगच्छति तथैव अत्रापि समानानि, परन्तु अहं चिन्तितवती समस्तपदानि न कर्तव्यम् इति मम मनसि आसीत्। अस्तु, चिन्ता मास्तु। अत्र अव्यक्तसंज्ञके इति अकारान्तपदमस्ति, पुल्लिङ्गपदम्, अपि च सप्तमी एकवचनं वर्तते। अत्र स्वौजसमौट् इत्यनेन तत्र ङी प्रत्ययः भवति। ङी इत्यस्य अनुबन्धलोपानन्तरम् इ इति अवशिष्यते। तर्हि तत्र अव्यक्तसंज्ञकयोगः इ आद्गुणः इति गुणः कृत्वा अव्यक्तसंज्ञके इति रूपं प्राप्तं। समानं। सो ङी प्रत्ययः गुणे कृते अव्यक्तसंज्ञके। अग्रिमः श्लोकः। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये इति अस्ति। कायेन इति प्रथमं शब्दं। काय इति अकारान्तपुल्लिङ्गः तृतीया एकवचने,
तत्र टा इति प्रत्ययः स्वौजसमौट् इति कृत्वा टा प्रत्ययः अनुबन्धलोपानन्तरम् आ इति अवशिष्यते। तर्हि अत्रापि समानरीत्या अत्र काययोगः आ इति इदानीं टा अस्ति इति कृत्वा क्षम्यताम् अत्र टाङ् इनात् स्याः इति कृत्वा टा स्थाने इनादेशः भवति। अतः काययोगः इन आद्गुणः गुणः कृत्वा तत्र कायेन इति रूपं सिद्ध्यति। अत्र काय काय शब्दः अकारान्त पुल्लिंग शब्दः तृतीया एकवचन प्रत्ययः अस्ति। काय टा टाङ् इनात्स्याः इत्यनेन काय अण्ड् इन इति भवति। आद्गुणः कायेन। अग्रिमं बुद्ध्या इति अस्ति। मनसा इति हलन्तपदमस्ति, अतः त्यक्त्वा बुद्ध्या इति इकारान्त स्त्रीलिङ्गपदं तृतीया एकवचनम् अत्रापि। तर्हि स्वौजसमौट् इति सूत्रेण तत्र टा प्रत्ययः विधीयते, अवशिष्यते तत्र आकारः एव। तर्हि बुद्धियोगः आ। इदानीम् अत्र यण सन्धिः कृत्वा अत्र इको एणाचि इत्यनेन बुद्ध्या इति रूपं प्राप्तम्। धन्यवादः। धन्यवादः। बुद्धि आ इति भवति। सो बुद्धि शब्दः इकारान्तः ह्रस्व इकारान्तः स्त्रीलिङ्गः तृतीया एकवचनं बुद्धिता। अत्र किमपि विशिष्य कार्यं नास्ति। इको एणचि यणादेशः भवति बुद्ध्या इत्येव। सो अग्रिमम् अहमेव वदामि वा महोदय? अन्य अस्तु अस्तु पृच्छामि। नेक्स्ट् रौण्ड् आगच्छति चेत् उमादेवी भगिनी। नमस्ते भगिनी। नमस्ते भगिनी। नमस्ते भगिनी, श्रूयते? उमादेवी भगिनी वा? या उमादेवी भगिनी। कैवल्यः केवलैः अकारान्त पुल्लिंग तृतीया विभक्ति बहुवचन शब्दः। सो केवला प्लस बिस सो अतो बिस ऐस् इत्यनेन ऐस् आदेशः भवति। केवला योगे ऐस् सो वृद्धि अकार ऐकारयोः वृद्धिरादै चित्यनेन वृद्धिः केवलैस् ऋत्व विसर्गौ केवलैः। श्रूयते वा? श्रूयते भगिनि, श्रूयते। अग्रिमं वदामि। एकनिमिषम्। सो केवल शब्दः केवल तृतीया बहुवचनं केवल भिस् इति। अतो भिस् ऐस् इत्यनेन ऐस् आदेशः वृद्धिः केवलैः ऋत्वविसर्गं कृत्वा केवलैः। सो इन्द्रियैः समानम्। इन्द्रियैः समानमेव। सारी इन्द्रियैः अकारान्त पुल्लिंग तृतीया समानमेव। इन्द्रियैः इन्द्रिया प्लस बिस् अतो बिस् ऐस् इत्यनेन ऐस् आदेशः वृद्धिरेचि इत्यनेन वृद्धिः सो वृद्धैस् ऋत्व विसर्गौ वृद्धि इन्द्रियैः। अस्तु, समीचीनं। धन्यवादः। धन्यवादः भगिनी। इन्द्रिय शब्दः भिस् प्रत्ययः भिसः ऐस् आदेशः इन्द्रिय ऐस् वृद्धिः ऋत्व विसर्गौ इन्द्रियैः। मैथिली भगिनी, मैथिली रामस्वामी। नमस्ते भगिनी। संगम अस्ति वा? अकारान्त पुल्लिंग द्वितीया विभक्ति एकवचनं संग द्वितीया विभक्ति एकवचन प्रत्यय अम् अस्ति। संगयोग अम् अमि पूर्व इत्यनेन संगम एव भवति।
शुद्धिया शुद्धये शुद्धये आत्मशुद्धये इति आत्मशुद्धये आत्मशुद्धि इकारांत स्त्रीलिंग आत्मशुद्धि शब्दः चतुर्थी विभक्ति एकवचनं ङे प्रत्ययः शुद्धि योग ङे अत्र लशक्व तद्धिते इत्यनेन इत्संज्ञा लोपः भूत्वा शुद्धि ए घेर्ण्यति इत्यनेन इकारस्य गुणः शुद्धे ए एचोयवायावः इत्यनेन शुद्धये। समीचीनं, धन्यवादः भगिनी। धन्यवादः। सो संगम संग अम द्वितीया एकवचनम् इत्यतः अम प्रत्ययः अमिपूर्वः सुपूर्वरूपः संगम। आत्मशुद्धये आत्मशुद्धिः आत्मशुद्धि इति इकारान्तः स्त्रीलिङ्गः। सो चतुर्थी एकवचनं आत्मशुद्धि ये घेर्निति इत्यनेन गुणः भवति। सो आत्मशुद्धे ये च अयादेशः आत्मशुद्धये। वस्तुतः अत्र ह्रस्व इकारान्तः अस्ति, स्त्रीलिङ्गः अस्ति, अतः एतत् ङिति ह्रस्वस्य इत्यनेन नदी संज्ञापि विकल्पेन भवति। सो यदि नदी संज्ञा अस्ति तदा आडागमः भवति, पुनः तत्र आत्मशुद्ध्यै इति भवति, परन्तु अत्र आत्मशुद्धये। सो विकल्प नदी संज्ञा यदा नास्ति तदा घी संज्ञा भवति, तदा एवं रूपेण रूपं प्राप्यते। गुणः पुनः अयादेशः आत्मशुद्धये इति। सो अत्र आत्मशुद्धये इत्येव शब्दः अस्ति। सो तथैव प्रक्रिया भवति। अग्रिमः श्लोकः। अखिला सुरेश, अखिला भगिनी। अखिला भगिनी, can you hear me? अखिला भगिनी, नमस्ते भगिनी, श्रूयते वा? श्रूयते। अस्तु भगिनी, अहं वक्ष्यामि। एकोइंग भगिनी, एको श्रूयते। न जाने किमर्थम् इति। You want to mute my mic? किं भगिनी? लॉग आउट, एकवारं लॉग आउट कृत्वा पुनः आगमिष्यामि भगिनी। धन्यवादः। पद्मश्री भगिनी। नमस्ते भगिनी। पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्यार्हसि देव सोढुम्। पिता इव अत्र सो पिता इति प्रथमशब्दः ऋकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचन पितृशब्दः। पितृसु अनुबन्धलोपे पितृस् ऋदुषनस्फुरुदंसो नेहसाञ्च इति सूत्रेण अनङ्गादेशः। पितन् स सर्वनामस्थाने च सम्बुद्धौ इत्यनेन अङ्गस्य उपधादीर्घः पितान् स् सुतिस्य प्रक्तः हल् इत्यनेन सुलोपः पितान् न लोपः प्रातिपदिकान्तस्य इति न लोपः पिता। समीचीनम्। अस्तु, सो पिता पितेव इत्यस्ति, अत्र पिता इव सेव सन्धि विच्छेदः। सो पिता इत्येव शब्दः ऋकारान्तः पितृशब्दः। पिता पितृस् ऋदुषनस्फुरुदंसो नेहसांच इति सूत्रेण सुप्रत्यये परे
अनङ् आदेशः भवति सो ऋत् इति अस्ति किल सो ऋदन्तशब्दानां असम्बुद्धि सुप्रत्यये परे अनङ् आदेशः भवति तितन् सर्वनामस्थाने च असम्बुद्धौ इत्यनेन उपधा दीर्घः सो नकारान्तस्य शब्दस्य नाम अङ्गस्य उपधायाः दीर्घः भवति अत्र उपधा अस्ति अकारः तस्य दीर्घः भवति पितान् हल्याभ्यो दीर्घाच्युतस्य प्रक्तं हल् इत्यनेन सुलोपः देन् नलोपप्रातिपदिकान्तस्य इत्यनेन नलोपः भवति पिता इति अस्तु अग्रिमं पुत्रस्य पुत्रस्य पुत्र अकारान्त पुल्लिङ्ग षष्ठी एकवचन पुत्र शब्दः पुत्र नस् इति प्रत्ययः अनुबन्धरूपे पुत्र अस् इति भवति टानसि नसामिनात् स्याः इत्यनेन अस् प्रत्ययस्य स्य आदेशः भवति पुत्रस्य योजनेन पुत्रस्य अन्यत्र गतम् पुत्रस्य पुत्रशब्दः षष्ठी एकवचने नस् अस् प्रत्ययः ताङस् नसामिनास्याः इत्यनेन नसः स्य आदेशः सो पुत्रस्य इति भवति अग्रिममपि वदामि वा अग्रिमम् अन्यं कामपि पृच्छामि अग्रिम रौण्ड् मध्ये अस्तु धन्यवादः धन्यवादः भगिनी अखिला भगिनी युर् बैक् नौ इदानीं श्रूयते वा श्रूयते सम्यक् श्रूयते अस्तु धन्यवादः भगिनी भगिनी प्रथमं पूर्वतनश्लोकात् एकः प्रश्नः अस्ति तत्र केवलैः इति पुल्लिङ्गशब्दः इति दत्तम् अस्ति किन्तु तत्र इन्द्रियैः इति नपुंसकलिङ्गशब्दस्य विशेषणं भवति खलु तस्मात् तत्र यद्यपि पुल्लिङ्गनपुंसकलिङ्गयोः समानरूपं भवति तथापि तत्र केवलैः इति नपुंसकलिङ्गे एव भवति खलु तत्र इन्द्रियाणि इन्द्रियम् इति नपुंसकलिङ्गम् अस्ति वा आम् इन्द्रिय इति नपुंसकलिङ्गपदम् इन्द्रियाणि प्रमातीनि इति श्लोके अपि भवति खलु तत्र सत्यं सत्यं तत् सो यस् इन्द्रियैः इत्यपि नपुंसकलिङ्गमेव केवलैः इत्यपि नपुंसकलिङ्गं नाम रूपे प्रक्रियायां कोऽपि भेदः नास्ति परन्तु शब्दः मूलतः नपुंसकलिङ्गं यस् यस् भगिनि अस्तु धन्यवादः भगिनि इदानीम् अस्तु अत्र सखा इति शब्दस्य अत्र सखी इति इकारान्त पुल्लिङ्गशब्दः सखी सु इति स्वौजसमू षष्ठाभ्याम् इति अनेन अत्र सु इति प्रत्ययः प्रथमा एकवचनविवक्षायां पुनः उपदेशे जनुनासिकैः तस्य लोपः इत्यनेन स् इति अवशिष्यते सखी योगः स् अनङ् सौ इति इत्यनेन अनङ् आदेशः सकन् स् इति भवति सर्वनामस्थाने च सम्बुद्धौ इति उपधायाः दीर्घः सखान् स् इति भवति हल्याभ्यो दीर्घात् इत्यनेन तत्र सकारस्य लोपः भूत्वा सखान् अवशिष्यते नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भूत्वा सखा इति रूपं सिद्ध्यते समीचीनं सो सखा इति शब्दः अस्ति वस्तुतः प्रातिपदिकं सखी प्रातिपदिकं सखी शब्दः इकारान्त पुल्लिङ्गः सखी शब्दः सखी इस् अनङ् सौ सो सखी शब्दस्य विशिष्ट सूत्राणि सन्ति अनङ् सौ इत्यनेन अनङ् सखी शब्दस्य अनङ् आदेशः भवति सौ सुप्रत्ययपरे सखन् सर्वनामस्थाने च सम्बुद्धौ इति उपधा दीर्घः सकान्स् देन् हल्याभ्यो दीर्घः तस्य प्रथमं हल् इति सुलोपः नलोपः सो यु गेट् सखा नलोपे कृते सखा इति भवति अग्रिम पदमपि वक्ष्यामि वा सख्युः
इति अस्ति। अत्र पुनः सखी इति इकारान्त पुल्लिङ्गशब्दस्य षष्ठी एकवचन रूपम् अस्ति। अत्र पुनः सखी अत्र सौजसमुच्चष्टाभ्याम् इत्यनेन षष्ठी एकवचन विवक्षायां न्यस् इति प्रत्ययः भवति। लोपानन्तरम् अस् अवशिष्यते। सखी योगः अस् इति भवति। सख्य अस् इति इको एनचि भूत्वा सख्य अस् इति भवति। पुनः क्यत्यात् परस्य इति अकारस्य उकारादेशः भूत्वा सख्य उस् इति भवति। अनन्तरं सख्युस् इति सख्युर् अनन्तरं सख्युर् ससजुषोरुः इति अनेन सख्युर् इति भवति। खरवसानयोर् विसर्जनीयः इत्यनेन सख्युः इति रूपं सिद्धम्। अस्तु भगिनि, धन्यवादः। धन्यवादः भगिनि। सख्युः, सखी शब्दः षष्ठी एकवचन प्रत्ययः सखीमस्। यणाद् इको एनचित् यण् सख्य अस्। So now we have ख्य, so ख्यत्यात् परस्य इत्यनेन ख्य इत्यस्मात् परस्य नसः अकारस्य उकारादेशः भवति। सो ऋतौ इति अस्ति, तस्मात् उकारः इति अनुवर्तते, उस् इति भवति। सख्युस् इति ऋत्वं विसर्गः सख्युः। सो अत्र ख्यत्यात् परस्य इत्यनेन अकारस्य उकारादेशः, तदेव प्रधानम्। गीता चंद्रशेखर भगिनी। अपूर्व जोशी। तो साई नव्या। प्रिय सु, प्रिय शब्दः अकारान्तः पुल्लिङ्गः प्रथमाविभक्तिः एकवचनं। ततः प्रिय ऋ ससजुषोरुः इति ऋत्वं, खरवसानयोर् विसर्जनीयः इति विसर्गः प्रियः इति रूपं सिद्ध्यते। प्रिय ये इति तत्र ञेर्यः इति आदेशः प्रिय य इति भवति। सुपिच इति दीर्घः कस्य भवति वदति? प्रिया, प्रियः तदनु प्रियाय। वस्तुतः मयापि तथैव चिन्तितं, परन्तु भगिनी क्लारिफै कृतवती। अत्र प्रिया, एकनिमिषं, गो टु दट् श्लोक वन्स्। तत्र विसर्गस्य लोपः भवति तत्र खलु आकारस्य कारणात् प्रिया इति। एकनिमिषं, क्षम्यताम्। प्रियायाः। तदेव। प्रियः प्रियायार्हसि देवसोढुम् इति अस्ति। प्रियाय इति अस्ति। एतद् वस्तुतः प्रियायाः अण्ड् अर्हसि। तत्र आर्षः किं वा? तत्र सवर्णदीर्घः। आम्। सो प्रियायास् इति भवति, प्रियायास् इति भवति। पुनः ऋत्वं प्रियायार् प्लस् अर्हसि इति भवति। पुनः भो भगो अघो अपूर्वस्योषि इत्यनेन यकारादेशः भवति, लोपः भवति, लोपशाकल्यस्य इत्यनेन लोपः भवति। प्रियाया अण्ड् अर्हसि। अत्र पुनः आर्षप्रयोगः अस्ति सवर्णदीर्घे कृते, प्रियाया यार्हसि इति भवति। सो वस्तुतः अत्र प्रियायाः इत्येव विवक्षितः शब्दः अस्ति।
तत्र प्रिया प्रिया इति आकारान्तः स्त्रीलिङ्गः षष्ठी विभक्तिः एकवचनं तत्र प्रिया ततः गस् इति स्थिते तत्र आण् इति आडागमः प्रिया आ अस् इति ततः आटश्च इति वृद्धिः तदा प्रिया प्रिया याः क्षम्यतां तत्र याडा तत्र आण्णतेन अस्ति तत्र याडापः इति सूत्रेण याडागमः भवति प्रिया या अस् इति ततः अकसवर्णदीर्घे इति सवर्णदीर्घे प्रिया यास् इति भवति ततः तत्र ससजुषोरुः इति रुत्वं भवति प्रियायार् इति ततः खरवसानयोर् विसर्जनीयः इति विसर्गः प्रियायाः इति। समीचीनं धन्यवादः। सो प्रियायाः आकारान्त स्त्रीलिङ्गः षष्ठी एकवचनं प्रिया अस् अत्र आबन्त शब्दः अस्ति पुनः नस् इति ञित् प्रत्ययः सो वी हैव सीन द याडापः सो ञित् प्रत्ययानां याट् इति आगमः भवति सो प्रिया या अस् दीर्घः सो प्रियाया वृत्तविसर्गो कृत्वा प्रियायाः। धन्यवादः। श्यामला भगिनी देव देव अकारान्त पुल्लिंग संबोधन प्रथमा एकवचन विवक्षायां सुप्रत्ययः उपदेशे तस्य लोपः हे देव एङ् रस्वात् सम्बुद्धौ सकारलोपः। The sutra is एङ् ह्रस्वात् सम्बुद्धेः. So the full sutra is that. Next one. So हे देवस् एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सुलोपः भवति तावदेव. So हे देव. अग्रिमः नान्यं गुणेभ्यः कर्तारम् अन्यम् अकारान्त पुल्लिंग सर्वनाम शब्दः अन्यः अन्यम् अमिपूर्वः अन्यं द्विवचन द्वितीय विभक्ति एकवचन विवक्षायाम् अम् प्रत्ययः अन्य प्लस अमिपूर्वः अन्यम् इति पूर्वरूपम्। गुणेभ्यः अकारान्त पुल्लिंग गुणशब्दः चतुर्थी पंचमी बहुवचन विवक्षायां भ्यस् प्रत्ययः गुणेभ्यस् बहुवचने जल्येत् इति हेत्वं गुणेभ्य ऋत्व विसर्गे गुणेभ्यः। धन्यवादः। कर्तारम् एकनिमिषम्। सो गुणेभ्यः गुणशब्दः पंचमी चतुर्थी पंचमी उभयमपि भवति बट अत्र पंचमी बहुवचनं गुणेभ्यः गुणभ्यस् इति बहुवचने झल्येत् गुणे एत्वं भवति साङ्गस्य एत्वं भवति गुणेभ्यस् ऋत्वविसर्गौ गुणेभ्यः। कर्तारम् अकारान्त पुल्लिंग कर्तृशब्दः द्वितीय एकवचनं कर्तृशब्दः कर्तृ ऋतोङि सर्वनामस्थानयोः उरण् रपरः कर्तारम् अप्तृन्तृच् इति उपधा दीर्घः कर्तारम्। कर्तृशब्दः कर्तृ अम् ऋतोऽग्नि सर्वनामस्थानयोः अम् इति सर्वनामस्थान प्रत्ययः अस्ति सुसूट अनपुंसकस्य इत्यनेन अम् सर्वनामस्थान सो ऋतोऽग्नि सर्वनामस्थानयोः इत्यनेन ऋदन्तस्य अङ्गस्य गुणः भवति फॉलोड बाय उरण् रकारः कर्तर् अम् अप्तृन्तृच् so this kartra is a trijanta shabda so this comes under aptृन्तृच् so anena sutra aptृन्तृच् swasrena aptृनेश anena sutrena उपदा दीर्घः भवति सो दीर्घे कृते कर्तारम् इति भवति। भवानी भवानी भगिनी
कृतिका भगिनी, कृतिका श्रीराम। महालक्ष्मी भगिनी। I'm trying to ask people who have not raised hands also, but Shri Geeta Bhagin. Okay. Sudha Bhagini, Sudha Shrikant. Pravina Bhagini. आं महोदय, अहं वदामि। द्रष्टा। अहं मम फैल् उद्घाटयितुं, अस्तु भगिनि, अहं वदामि। एकनिमिषं। द्रष्ट्रा, राइट? द्रष्टा, द्रष्टा। मूलशब्दः अस्ति द्रष्टृ, सुप्रत्ययः प्रथम एकवचन विवक्षायां द्रष्टृ स। उपदेशे अजनुनासिक इति उकारस्य लोपः। तत्र रित् शनस्य पुरुदंशो नेहसांश्च इति सूत्रेण अनङ्ग आदेशः द्रष्टन् स। तदनन्तरं द्रष्टान् स। अप्तृ स्वश्रु नप्तृ नेष्टृ त्वष्टृ क्षत्रु होतृ पोतृ प्रशास्त्री नाम इति उपधा दीर्घः। दृष्टान् स। तदनन्तरं सकारस्य लोप हल् ज्ञाभ्यो दीर्घासुतिस्य अपृक्तं हल् इति सलोपः। अनन्तरं न लोप प्रातिपदिकान्तस्य इति नकारस्य अपि लोपः दृष्टा इति रूपसिद्धि। समीचीनम्। अत्र वस्तुतः अप्तृन्तृच् एव भवेत्, मया दोषः कृतः। सो द्रष्टन् द्रष्टृस् विदूषणस्फुरदंसो अनेहसां च इत्यनेन अनङ्ग आदेशः भवति द्रष्टन्स्। सो दिस् इस् द्रष्टा, द्रष्टृस् त्रिजन्तम्। सो अप्तृन्तृच् इत्येव भवति। सो कृदन्त अस्ति, अतः अप्तृन्तृच् आगच्छति चेत् सम्यक् भगिनि। Okay, so even I'm confused. Okay, we'll get it clarified. So gata भगिनी अत्र अप्तृन्तृच् एव भवितुम् अर्हति भगिनी। अत्र त्रिजन्तं तदेव तदेव। सो अप्तृन्तृच् इत्यनेन परन्तु अत्र नकारान्तम् अपि अस्ति। किन्तु धातुतः निष्पन्नः, अतः आम् दृश् धातु योग त्रिच् प्रत्यय। आम् तदेव न त्रिच् इति नकारान्तः अस्ति। सर्वनामस्थाने असम्बुद्धौ अपि भवितुम् अर्हति इति। तस्य सर्वनामस्थाने च संबुद्धौ इत्यस्य निमित्तम् अस्ति नान्तस्य उपधायाः। सो दिस् इस् नान्त, इट् इस् देर्, दट्स् वै ऐ गाट्। किन्तु त्रिजन्तं खलु एतत्। यत्र पितृशब्दः मातृशब्दः तेषां कृते एव सर्वनामस्थाने च असम्बुद्धौ इति सूत्रं कार्यं करोति। त्रिजन्तम् अस्ति परन्तु नकारान्तम् अपि अस्ति अत्र। सो ऐ इवन् ऐ एम् हाविङ्ग् डौट्, संशयः अस्ति। We'll get it clarified. सौम्या भगिनी समीकृच्छामः। अस्तु भगिनि, अग्रिमे वदामि। अत्र उपधा दीर्घः भवति परन्तु
किं सूत्रम whether it is sarvanamastane or aptrintrich, I will ask her. So drashtans हल्न्याभ्यतिकस्य पृक्तं हल् इति सुलोपः नलोपः द्रष्टा इति। अग्रमं वदामि वा? ग्राम आविश्य च भूतानि धारयामि अहं ओजसा। परम् इति अस्ति किल भगिनी? परं मद्भावं द्वयोरपि अस्ति भगिनी। ओ अस्तु, अहं न कृतवती। अस्तु, लेट् मी प्रयत्नं सरलमेव अस्ति। अम्मेव द्वितीय एकवचनमेव, द्वितीय एकवचनम् अम् प्रत्ययः। अहं श्लोक एव न द्रष्टुं शक्नोमि। No, you can just tell the form. Param ityeva. परम इत्येव पर शब्द अस्ति अकारान्त, द्वितीय एकवचनम् अम् प्रत्ययस्य विवक्षायाम् अमिपूर्वः इति परम् अमिपूर्वः पूर्व एकादेशः। मुझे वो अपना श्लोक ही नहीं मिल रहा है। अस्तु भगिनी, अत्र नपुंसकलिंग वा पुल्लिंग वा कथं जानीमः परम् इति? भावम् अस्ति चेत् भावशब्द मद्भावः, परन्तु परं वेति इत्युक्ते परम् इति सामान्यतया ब्रह्मन् इति चिन्तयामश्चेत् तत्र नपुंसकलिंग भवति वा इति शङ्का। अत्र मद्भावम् अस्ति किल, सो मद्भावः इति पुल्लिङ्गे एव अस्ति, भावशब्दः पुल्लिङ्गे एव अस्ति। अस्तु, मद्भावम् इति अपि करणीयं वा? आम्, करोतु, तदपि समानरीत्या एव भवति। आम् आम्, मद्भावः अमिपूर्वः मद्भावम्। मद्भाव अम् अमिपूर्वः मद्भावम्, पूर्वरूपं मद्भावं, तावदेव। धन्यवादः। पंचम श्लोक एकनिमिषं। यस् भगिनी, तत्र अप्तृन्तृच् वा नो चेत् ऋतङि सर्वनामस्थाने च सम्बुद्धौ वा इति शङ्का अस्ति। परन्तु यदि सङ्घर्षः भवति तर्हि परसूत्रं बलवत् इति कृत्वा अप्तृन्तृच् इति स्वीकर्तुं शक्नुमः वा? यतोहि 6-4-11 अस्ति, अपि च पूर्वस्थानसूत्रमस्ति 6-4-8 इति। भवितुमर्हति। अग्रमी श्लोकं भगिनी, अत्र मद्भावम् इत्यस्य तत्र परम् इत्यस्य तत्र विषय किमपि सम्बन्धः नास्ति। किमर्थम् इत्युक्ते सः मद्भावम् अधिगच्छति इति भवति तत्र। तदेव अहमपि चिन्तितवती। परम् इत्युक्ते परं वेति इति तत्र गच्छति, तत्र अन्वयः तत्र गच्छति, तदनन्तरं सः मद्भावम् अधिगच्छति अन्वयः भवति। तर्हि परम् इति नपुंसकलिङ्गं भवितुम् अर्हति इति। भवितुम् अर्हति भगिनि। अग्रमी श्लोक करणीयं वा भगिनी? वदतु। गाम् आविश्य च भूतानि धारयाम्यहम् ओजसा। गाम् इति शब्दः गौ शब्द द्वितीय एकवचन विवक्षायाम् अम् प्रत्ययः औतों शशोः इति गा प्लस अ इति सवर्ण दीर्घ कृत्वा गाम् पूर्वपरयोः एकादेशः गाम् इति सिद्ध्यते। अत्र सवर्णदीर्घः नास्ति। गो, so we have go शब्दः, go am, so auto अंशसोः, the sutra itself gives the आकारः, so ओकार आकारयोः पूर्वपरयोः स्थाने आकारादेशः विधीयते, so गाम् इति भवति। it is not सवर्णदीर्घः, सवर्णदीर्घस्य निमित्तं नास्ति अत्र। So we have go and अत्र ओकारः अस्ति, अकारः अस्ति, उभयोः स्थाने आकारः एकादेशः भवति, गाम् इति भवति। भगिनी, अत्र पुनः गो इति शब्दः स्त्रीलिङ्गे, अत्र गो इति भूमिः इत्यस्मिन् अर्थे एव अस्मिन् श्लोके उक्तम् अस्ति।
तस्मात् गो इति स्त्रीलिङ्गे भवति अत्र भूमिम् आविश्य भूतानि धारयामि महोजसा इति भवति तत्र अस्तु धन्यवादः किन्तु पुल्लिङ्ग स्त्रीलिङ्ग शब्द रूपाणि समानरूपं भवति समानमेव अग्रे गच्छामि अग्रिमम् आह्वयामि अस्तु धन्यवादः भगिनी धन्यवादः भगिनी हेमा भगिनी क्षम्यतां भगिनि अग्रिमशब्दः ओषधिः इति अस्ति ओषधिः इति दीर्घः अपि भवति ह्रस्वः अपि भवति अत्र ओषधिः इति निर्दिष्टं दीर्घं स्वीकरोमि वा ह्रस्वं वा भगिनि इकारान्तः इति एतत् द्वितीया बहुवचने रूपम् अस्ति ओषधिः इति ओषधि शब्दः प्रातिपदिकम् ओषधि ओषधि दीर्घमपि अस्ति वा इति न जानामि अहं चिन्तितवती दीर्घमपि अस्ति इति चिन्ता मास्तु इदानीं ह्रस्वः ह्रस्वः अस्तु तर्हि इकारान्त स्त्रीलिङ्गः द्वितीया बहुवचनम् ओषधि योगः द्वितीया अत्र शस् इति आगच्छति तर्हि अस् इति अवशिष्यते ओषधि योगः अस् इति इदानीं ओषधि इति स्त्रीलिङ्गपदमस्ति प्रथमयोः पूर्वसवर्णः इति कृत्वा दीर्घत्वं प्राप्य ओषधि योगः अस् ओषधीस् इति भवति ओषधीस् प्रथमयोः पूर्वपरयोः स्थाने पूर्वरूपादेशः इति कृत्वा ओषधीस् इति भवति तदनन्तरं ऋत्वविसर्गौ कृत्वा ओषधीः ओषधीर्ससर्जुषोरुः अपि च खरवसानयोर्विसर्जनीयः इति कृत्वा ओषधीः इति सो ओषधि दीर्घः अस्ति वा इति न जाने सो अत्र ओषधि शब्दः शस् द्वितीया बहुवचनं ओषधीः इति द्वितीया शस् प्रथमयोः पूर्वसवर्णः इति दीर्घः पूर्वसवर्णदीर्घः ओषधि ऋत्वविसर्गौ ओषधीः यथा मतीवत् सुमतीः तादृशमेव ओषधीः ह्रस्वैकारः तदनन्तरं सर्वाः इति अस्ति सर्व इति अकारान्तात् टाप् प्रत्ययं योजयित्वा तत्र सर्वा इति स्त्रीलिङ्ग आकारान्त प्रातिपदिकं वर्तते सर्वाः इति अत्र श्लोके द्वितीया इति आगच्छति सर्वाः सोमो तर्हि द्वितीया बहुवचनमेव अत्रापि तर्हि सर्वायोगः शस् इत्येव भवति स्वौजसमौट् इति कृत्वा शस् अस् इति अवशिष्यते प्रथमयोः पूर्वसवर्णः अत्रापि समानकार्याणि भवन्ति सर्वास् ऋत्वविसर्गौ सर्वा प्रथमयोः पूर्वसवर्णः नास्ति अकसवर्णे दीर्घः सो दीर्घात् जसि च इत्यनेन निषेधः अस्ति क्षम्यतां दोषः जातः समीचीनं भगिनी दीर्घ इति तु जस् प्रत्यय एव जस् प्रत्ययपरे एव शस् प्रत्ययपरे नास्ति खलु सत्यम् इचि अपि च प्रथमयोः पूर्वसवर्णः एव भवति किल आं भगिनि प्रथमयोः पूर्वसवर्णः एव तदेव भवति प्रथमयोः पूर्वसवर्णः एव First I have done just iti कृतवती ततः अस्तु अत्र प्रथमयोः पूर्वसवर्णः एव क्षम्यता आदौ अहं जस् इति कृतवती आसम् अतः सो सर्वा अत्र प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णः ऋत्वविसर्गौ सर्वाः धन्यवादः भगिनी उमादेवी भगिनी सोमः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनः सोमा शब्दः सोमा प्लस सु अनुबंध लोपानन्तरं स अवशिष्यते सोमा सु ससजुषोरुः इत्यनेन ऋकार करवसानयोर् इत्यनेन विसर्गः
सोमः सो ऋत्वं विसर्गः सोमः सोम रसात्मक एतदपि अयं शब्दः अपि समानरीत्या एव भवति समानरीत्या भवति वदतु एकवारं वदतु रसात्मक प्लस सु अनुबंध लोपानन्तरं स ऋत्व विसर्गौ रसात्मकः तावदेव सोमः रसात्मकः करोति वा सप्रत्ययं रूपं साधयेत उदाहरणवाक्यमपि वक्तव्यम् वाक्यम I am not good in constructing the वाक्यम प्रयत्नं करोमि हे धेनु सु अनुबंध लोपानन्तरं स अवशिष्यते सो हे धेनु सु अनुबंध लोपानन्तरं हे धेनु सु तत्र रस्वस्य गुणः इत्यनेन हे धेनो भवति हे धेनो सु आमेले येंग रस्वात् संबुद्धौ इत्यनेन सुलोपः हे धेनो येंग रस्वात् संबुद्धेः the sutra is वाक्यं वदामि but it is not correct हे धेनो one निमिष वत्सस्य हे धेनो वत्सस्य अत्र अस्ति not correct madam हे धेनो वत्सः अत्र अस्ति वत्सः अत्र अस्ति वत्सः अत्र अस्ति थैंक यू उपदेश धन्यवादः भगिनी धन्यवादः पार्वती भगिनी हरि ओम भगिनी स्वस्त्र प्लस जस् सौजसमौषष्टाभ्याम् इति सूत्रेण प्रथमा विभक्ति एकवचन रूपम् अस्ति जस् इत्संज्ञानन्तरं टुटु तस्य लोपः तदनन्तरम् अस् भवति स्वस्त्र अस् स्वस् देन् स्वस् अर् अस् विल् कम् दट् इस् ऋतोङ्गि सर्वनामस्थाने च सो ऋकारस्य स्थाने अर् भवति देन् स्वस् आर् भवति दीर्घः अप्रुन्तृ स्वसृन् रप्तृन् रेष्टृ त्वष्टृ क्षतृ होतृ पोतृ प्रशास्तॄणाम् इति अङ्गस्य उपधायाः दीर्घः भवति देन् स्वसारः विल् कम् बै ऋत्वविसर्गौ अत्र the sutra is ऋतोङ्गि सर्वनामस्थानयोः that's I think you correct something क्षम्यतां ऋतोङ्गि सर्वनामस्थानयोः इत्यनेन गुणः भवति you get the guna and the guna is akara followed by or supported by the uran raparah so ar iti bhavati so sakshat I mean ar ityeva agachati parantu the actual vidhi is the guna she gets the guna and followed by uran raparah rekha okay so swastra as iti bhavati ऋतोङ्गि सर्वनामस्थानयोः so just is सर्वनामस्थान and ऋदन्तस्य अङ्गस्य गुणः भवति अकारः सूरन् रपरः इत्यनेन रपरः भवति स्वसर् अस् अप्तृन्तृच् सो स्वस्त्र इत्येव अत्र निर्दिष्टम् अस्ति विशिष्य सो स्वस्त्र छत्र नेष्ट्र क्षत्र होत्र इत्यनेन उपधा दीर्घः भवति स्वसारस् ऋत्वविसर्गौ स्वसारः वाक्यं तस्याः तिस्रः स्वसारः भवन्ति अस्तु समीचीनं स्वसारः नीत्वा वार्तालापं कुर्मः अस्तु अग्रिमं द्यो अस् द्यो ङस् सौजसमौ षष्ठाभ्याम् इति सूत्रेण षष्ठी एकवचन विवक्षायां ङस् प्रत्ययः भवति द्यौ अस् इस् लशक्व तद्धिते तस्य लोपः तदनन्तरम् अस् भवति देन् ध्यो I think I don't know whether I heard it wrong.
द्यो द्यौ नास्ति द्यो ओकारः एव ओकारः तदनन्तरं द्योस् इति गसि गसोश्च इति पूर्वरूपम् एकादेशः भवति। तदनन्तरं द्योः इति ऋत्वविसर्गौ रूपम् अस्ति द्योः। वाक्यं न लिखितवती भगिनी। द्यो इति आकाश सूर्यस्य स्वर्गः स्वर्गः आकाशः अपि भवितुमर्हति इति मन्ये, न जाने। स्वर्गः इति अस्ति द्यो इत्यस्य स्वर्गः इति। सो द्यो नस् अस्ति इति भवति। नसि नसोच्यते ओकारः अस्ति एङः इति अन्वर्तते। एङः परस्य नसि नसोः अतिपरे पूर्वरूपम् एकादेशः भवति। सो द्योस् इति भवति ऋत्वविसर्गौ द्योः इति रूपं। भगीरथप्रयत्नात् गङ्गानदी द्योः प्रावहत्। मीन्स् स्वर्गात् गङ्गानदी भगीरथस्य प्रयत्नकारणेन गङ्गानदी स्वर्गात् तस्याः प्रवाहः जातः इति। किन्तु अत्र पञ्चमी नास्ति, षष्ठी भगिनी वाक्यं दोषमस्ति। षष्ठी एव। सो एतद् वाक्यं शुद्धं नास्ति, अन्यत् किमपि चिन्तयितुं शक्यते। द्योः विस्तीर्णं वक्तुं न शक्यते इति वक्तुं शक्यते किल? द्योः विस्तीर्णं वक्तुं न शक्यते। द्योः विस्तीर्णता वक्तुं न शक्यते। वक्तुं शक्यते। नमस्ते भगिनी। भगिनी एवं वक्तुं शक्नुमः वा? द्योः प्राप्तिः सज्जनेभ्यः सरलमस्ति। समीचीनं। यस्, धन्यवादः। नमस्ते भगिनी। महालक्ष्मी भगिनी नमस्ते भगिनी। वदामि। नौ आम् सौजसमो इत्यनेन षष्ठी बहुवचन विवक्षायाम् आम् इति प्रत्ययः नौ आम् एचोयवायवः इत्यनेन आवादेशः नावाम् इति। नावां पङ्क्तिः द्रष्टुं सुन्दरमस्ति। अस्तु, समीचीनं। सो नौ आम् एचोयवायवः आवादेशः नावां। अतिवृष्टि समये नावां गतिः मन्दा चञ्चला च भवति। अग्रिमं वदामि वा? वदतु। मातृ नि शौचसमो इत्यनेन सप्तमी एकवचन विवक्षायां नि इति प्रत्ययः अनुबन्धलोपे कृते मातृ इति भवति। ऋतो नि सर्वनामस्थानयोः इति गुणः भवति। उरण्रपरः इति अर् इति भवति। मात् अर् इति भवति। मातरि भारतमातरि मम मनः स्निह्यति। समीचीनं, धन्यवादः भगिनी। धन्यवादः। सो मातृ नि इति अस्ति, मातृ इ। अत्र नि ऋतो नि सर्वनामस्थानयोः इति नि प्रत्ययः विशिष्य दत्तमस्ति। अस्य ऋदन्तस्य अङ्गस्य गुणः भवति। सो मातर् इति भवति मातरि। मातरि को वा न शिष्यति विश्वसिष्यति च। मैथिली भगिनी। दुहितृ सु प्रथमा विभक्ति एकवचन विवक्षायां सुप्रत्ययः दुहितृ स उपदेशे जननासिकयत् लोपानन्तरं दुहितन् स ऋतुशनस् पूर्वं शसो नेहसाम् इत्यनेन अनङ्गादेशः
ऋदुषण स्फुरदंसो नेहसां च इत्यनेन अनङ्-आदेशः दुहितान् स सर्वनामस्थाने च सम्बुद्धौ इति सूत्रेण उपधादीर्घः हल्याभ्यो दीर्घात् सुतिस्य प्रथम हल् इत्यनेन सकारस्य लोपः दुहितान् न लोप प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः दुहिता वाक्यं मम दुहिता रासायनिक अभियन्त्री समीचीनम् अस्तु सुदुहितृ ऋदन्तशब्दः अस्ति सुप्रत्ययः ऋदुषण स्फुरदंसो अनेन साञ्चेतेन सौ परे सुप्रत्यये परे अनङ् आदेशः भवति दुहितन् देन् नकारान्त अङ्गमस्ति सर्वनामस्थाने च सम्बुद्धौ इति उपधा दीर्घः दुहितान् सुलोपः नलोपः दुहिता किं वदति वा आम् वधू शस् उकारान्त नित्यस्त्रीलिङ्ग नदीसंज्ञकः वधू अस् लशक्वतद्धिते लोपः अनन्तरं वधू अस् शस् प्रत्यय अस् अत्र प्रथमयो पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घ एव भवति वधूस् ऋत्वे विसर्गे वधूः अन्तिमरूपं वाक्यं श्वश्रूः तस्याः आभरणानि वधूः अददात् वधूः तत्र चतुर्थी एव नाम दाने चतुर्थी इत्येव भवति किल तत्र चतुर्थी भवति एवं भवितुमर्हति श्वश्रूः वधूः प्रशंसितवती आह्वयति प्रशंसा आह्वयति सो वधू शस् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णः वधूस् ऋत्वविसर्गः ऋत्वविसर्गौ वधूः सो कौसल्यादयः मातरः वधूः अवलोक्य आनन्दिताः धन्यवादः भगिनी चित्रा भगिनी अस्तु भगिनि रज्जुटा सौजसमूट् इत्यनेन तृतीया विभक्ति एकवचन विवक्षायां टा प्रत्ययः लोपानन्तरं रज्जु आ इति भवति चुटु इत्यनेन लोपः रज्ज्वा इको एणचि इत्यनेन रज्ज्वा इति रूपं वाक्यं वयं सर्वे संसाररज्ज्वा बद्धाः सन्ति नाम संकीर्तनेन भगवत् स्मरणेन मुक्तिं प्राप्नुयाम समीचीनं वाक्यं अस्तु सो रज्जु आ इको एणचि इत्यनेन वकारादेशे रज्ज्वा यशोदा रज्ज्वा कृष्णस्य उदरं बद्धवती अतः एव तस्य दामोदरः इति प्रसिद्धं नाम अग्रिमं वदामि वा भगिनि वदतु भू ङि सौजसमोट् इत्यनेन सप्तमी विभक्ति एकवचन विवक्षायां ङि प्रत्ययः लशक्व तदिति तस्य लोपः इति लोपानन्तरं भू इ इति भवति अचिष्णु धातु ब्रुवां युवो युवङौ इत्यनेन उवङ् आदेशः भुवि इति रूपम् अत्र नदी संज्ञापक्षमपि अस्ति भगिनि अतः भू इ इत्यत्र ङेरां नद्यां नीभ्यः इति आमादेशः इकारस्य आमादेशः भू आम् अनन्तरम् आण्नद्याः इति आडागमने कृते भू आम् आटश्च इति वृद्धि कृते भू आम् इति भवति इको एणचि इत्यनेन भुवाम् इति रूपं द्वयोरपि अत्र पुनः अचिष्णु धातु ब्रुवाम् इत्येव भवति अत्र उवङ् आदेशः भवति
आटश्च अनन्तरं वा भगिनि? आमा. ओ आमाम् आम् सत्यं. This will anyway happen. Uvang adesha will anyway happen. आं भगिनि, उवङ् एव भवति. अस्तु अस्तु. वाक्यं भुवि अस्माकं भगिनि. So नदी संज्ञा पक्षम् अस्ति. So यदि so सामान्यतः यदा यत्र यत्र विकल्पः अस्ति, विकल्पः कश्चित् कार्यमस्ति, तदेव आदौ प्रवर्तनीयं भवति. So अत्र नदी संज्ञायाः विकल्पेन नदी संज्ञायाः प्रवृत्तिः अस्ति. तदेव प्रथमं वा? नदी संज्ञा भगिनी एकः प्रश्नः अस्ति अत्र ङिति ह्रस्वस्य इति विकल्पेन नदी संज्ञा वा यु स्त्रियाख्यां इति तेन भवति वा नदी संज्ञा? दीर्घ ऊकारान्तः खलु भू भगिनी. ङिति ह्रस्वस्य इत्यनेन एव भवति भगिनी विकल्पम्. अस्तु. अत्र भू इति भू नित्यस्त्रीलिङ्गः. ओके. सो अत्र विकल्पेन नदी संज्ञा भवति. सो आम् आदेशः भवति. देन् नदी संज्ञा कार्यं भवति. आण् इति आडागमः, आटश्च इति वृद्धिः. सो एतत् कृत्वा अनन्तरम् अचिष्णुधातुभ्रुवाम् इत्यनेन भुवाम् इति भवति. ओके. सो अपरस्मिन् पक्षे केवलम् अत्र उवङ् आदेशः एव भवति भुवि. वाक्यं वदतु भगिनि. भुवि अस्माकं जननं परोपकारार्थं भवेत्. एकं. भुवां जनाः तेषां गुणाः च विविधाः. समीचीनम्. सो भुवां और भुवि यदा धर्मस्य ह्रासो भवति, अधर्मस्य आधिक्यं भवति, तदा साक्षात् भगवान् अवतारं करोति. अस्तु, धन्यवादः. इतोपि एकमेव अस्ति. एकमेव अस्ति भगिनि. वदामि वा? वदतु भगिनि. अस्तु भगिनि. सरयू ङे सौजसमोट् इति चतुर्थी विभक्ति एकवचन विवक्षायां ङे प्रत्ययः. लोपानन्तरं सरयू ये. अनन्तरम् आण्णद्याः इति आडागमः भवति. सरयू आ ये इति आटश्च इति वृद्धिं कृत्वा सरयू ऐ. तत्रैव मम सन्देहः अस्ति. सरै वै इति रूपं भवति वा भगिनि? आमां सत्यं. वाक्यं तु न लिखितवती. अस्तु. सरयू ए अत्र उकारान्तः नित्यस्त्रीलिङ्गः नदी संज्ञां प्राप्नोति. आण्णद्याः इत्यनेन आडागमः, आटश्च इति वृद्धिः ऐ भवति. सरयू ऐ यणादेशः युको एनचि इत्यनेन वकारादेशः सरैवै. रघुवंशजाः सरैवै नित्यं पूजाम् अकुर्वन्. सो अभ्यासः समाप्तः. भगिनी somebody asked अत्र भू इत्यत्र किमर्थं यु स्त्रियाख्यौ नदी तेन नदी उत्तरं प्राप्तं भगिनि. आम्, उत्तरं प्राप्तं. उवङ् इत्युक्ते तत्र भू इति धातोः निष्पन्नः, अतः अचिष्णुधातुभ्वाम् इत्यनेन उवङ् आदेशः भवति. सो नयम् उवङ् स्थानावस्त्री इति तेन नदी संज्ञा निषिध्यते. पुनः ङिति ह्रस्वस्य वामि इत्यनेन ङित्सु प्रत्ययेषु आम् प्रत्यये परे च विकल्पेन प्राप्यते. So even though it is उकारान्त नित्य स्त्रीलिङ्गः, तथापि तत्र उवङ् आदेशः इति कारणेन निषेधः पुनः विकल्पेन प्राप्तिः इति ह्रस्वस्य. आम्, तदेव उत्तरं प्राप्तं भगिनि. किञ्चित् भ्रमः अजायत तस्मात् कारणात्. धन्यवादः भगिनि. अस्तु, इदानीं प्रश्नाः सन्ति चेत्. प्रश्नः अस्ति. यस् भगिनि. न भूसुदियोः. Will it apply in this bhuni shabda? How does that apply there? न भूसुदियोः says
Bhagini, because of that sutram only we get the Uvang Adesha. Because na bhu sudyoho itinena, that yed nishedam takes place, and so we get the Uvang. Yeah. And yatra Uvang praptah tatra punaha iti hraswascha itinena vikalpena nadi samya bhavati. तदेव कारणम् अत्र नेयं उवं स्थानावस्त्री इति सूत्रेण तत्र नदी संज्ञा निषिध्यते. So पुनः to bring back the नदी संज्ञा विकल्पेन, so न्यतिह्रस्वामी and न्यतिह्रस्वश्च इति उभाभ्यां सूत्राभ्यां नदी संज्ञा optionally. So that is the structure. भगिनी मम एकः प्रश्नः. अस्तु वदतु. दुहितृ शब्दस्य उपधादीर्घः कथं सिद्ध्यति? सर्वनामस्थाने च सम्बुद्धे एकनिमिषं. परन्तु न षट् स्वस्त्रादिभ्यः इति सूत्रमस्ति, निषेधसूत्रं. तत्र स्वस्र षट् ननान्दा दुहिता स्वसा. षट्स्वस्त्रादिभ्यः it is nisheda for what neep and top. For neep only it is nisheda. Atra kimapi nasti. But swasan you get it by aptrantach, no? Upadadhirgha. Which one you are asking? Swasa. See, the Shatswasradibhyah, this doesn't have any connection. No. Here, Sarvanamastane प्रश्नः एकवार उपधादीर्घः अप्त्रन्तृच् इत्यनेन न भवति वा? कुत्र? स्वस्त्र शब्दे वा? दुहितृ शब्दे दुहितृ प्रथमा विभक्ति. सर्वनामस्थाने च सम्बुद्धौ उपधादीर्घः इति. अत्र अप्त्रन्तृच् स्वस्त्र नप्त्र नेष्ट्र होत्र. अत्र तस्मिन् अंद लिस्ट मध्ये दुहितृ शब्दः नास्ति, अतः न भवति. तो हि स्वस्त्र शब्दः तद् लिस्ट मध्ये अस्ति. अप्त्रन्तृच् स्वस्त्र इति सः शब्दः निर्दिष्टः अस्ति, परन्तु दुहितृ शब्दः तस्मिन् सूत्रे निर्दिष्टः नास्ति, अतः अनेन सूत्रेण भवति. धन्यवादः. तावत् प्रश्नाः न सन्ति. अन्य कोऽपि प्रश्नाः सन्ति वा? Anybody has any question? भगिनी, मम सन्देहः अत्र भगवद्गीतायां श्लोके केवलैरिन्द्रियैरपि तदेव करणीयं न करणीयं वा? नपुंसकलिङ्गमेव. इन्द्रिय शब्दः इस् नपुंसकलिङ्ग. सो इन्द्रियैः केवलैः अपि इट्स् नपुंसकलिङ्ग only. But the prakriya that is why I did not actually do that. It's fine. न कृतवती. It's fine. So prakriya दृष्ट्या रूप दृष्ट्या अपि समानमेव. नपुंसकलिङ्ग शब्दः. So since it is same, प्रक्रियामपि समानरूपमेव भवति वा? आमां, सेम् समानमेव भवति. प्रक्रिया रूपम् उभयमपि समानं, परन्तु नपुंसकलिङ्ग शब्दः एव. अस्तु, धन्यवादः भगिनी. अन्ये केऽपि प्रश्नाः सन्ति वा? समापयामः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं. पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीं. धन्यवादाः. धन्यवादः भगिनी. धन्यवादः भगिनी. धन्यवादः भगिनी. धन्यवादाः.